గోవింద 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 सगण इंद्र सजोषा सजोषा इंद्र सगणः सजोषा इति सा जोषाः इंद्र सगणः सगण इंद्रेन्द्र सगणो मरुद्भिर्मरुद्भिः सगण इंद्रेन्द्र सगणो मरुद्भिः सगणो मरुद्भिर्मरुद्भिः सगणः सगणो मरुद्भिः सोमगो सोमं मरुद्भिः सगणः सगणो मरुद्भिः सोमम्
सगण इति सा गणः मरुद्भिः सोमगो सोमं मरुद्भिर्मरुद्भिः सोमं पिब पिब सोमं मरुद्भिर्मरुद्भिः सोमं पिब मरुद्भिरिति मरुतोभिः सोमं पिब पिब सोमगो सोमं पिब वृत्रहन् वृत्रहन् पिब सोमगो सोमं पिब वृत्रहन् पिब वृत्रहन् वृत्रहन् पिब पिब वृत्रहन् शूर शूर वृत्रहन् पिब पिब वृत्रहन् शूर वृत्रहन् शूर शूर वृत्रहन् वृत्रहन् शूर विद्वान् विद्वान् शूर वृत्रहन् वृत्रहन् शूर विद्वान् वृत्रहन् इति वृत्रहन्नो शूर विद्वान् विद्वान् शूर शूर विद्वान् विद्वान् इति विद्वान् जहि शत्रून् शत्रून् जहि शत्रु घोरपापशत्रून् जहि शत्रु घोरपा शत्रु घोरपापशत्रून् शत्रु घोरपमृधो मृधोपशत्रून् शत्रु घोरपमृधः अपमृधो मृधो पापमृधो नुदस्व नुदस्व मृधो पापमृधो नुदस्व मृधो नुदस्व नुदस्व मृधो मृधो नुदस्वाथाथ नुदस्व मृधो मृधो नुदस्वाथ नुदस्वाथाथ नुदस्व नुदस्वाथा भयम भयमथ नुदस्व नुदस्वाथा भयम् अथा भयम भयमथाथा भयं गृणुहि गृणुह्य भयमथाथा भयं गृणुहि अभयं गृणुहि गृणुह्य भयम भयं गृणुहि विश्वतो विश्वतस्कृणुह्य भयम भयं गृणुहि विश्वतः कृणुहि विश्वतो विश्वतस्कृणुहि गृणुहि विश्वतो नो नो विश्वतस्कृणुहि गृणुहि विश्वतो नः विश्वतो नो नो विश्वतो विश्वतो नः न इति नः उपयाम गृहीतोऽस्युपयाम गृहीत उपयाम गृहीतोऽसीन्द्रायेन्द्रायास्युपयाम गृहीत उपयाम गृहीतोऽसीन्द्राय उपयाम गृहीत इत्युपयाम गृहीतः असीन्द्रायेन्द्रायास्यसीन्द्रायत्वात्त्वेन्द्रायास्यसीन्द्रायत्वा इन्द्रायत्वात्त्वेन्द्रायेन्द्रायत्वा षोडशिने षोडशिने त्वेन्द्रायेन्द्रायत्वा षोडशिने त्वा षोडशिने षोडशिने त्वा षोडशिन एष एष षोडशिने त्वा षोडशिन एषः षोडशिन एष एष षोडशिने षोडशिन एष ते त एष षोडशिने षोडशिन एष ते एष ते त एष ते योनिर्योनिस्त एष ते योनिः ते योनिर्योनिस्ते ते योनिरिन्द्रायेन्द्राय योनिस्ते ते योनिरिन्द्राय योनिरिन्द्रायेन्द्राय योनिर्योनिरिन्द्रायत्वात्वेन्द्राय योनिर्योनिरिन्द्रायत्वा इन्द्रायत्वात्वेन्द्रायेन्द्रायत्वा षोडशिने षोडशिने त्वेन्द्रायेन्द्रायत्वा षोडशिने त्वा षोडशिने षोडशिने त्वा षोडशिने षोडशिन इति षोडशिने पूर्तेनैवैनगोस समर्थयति इत्यजिना इत्ययुध्यथा इत्यमुगो सङ्ग्राममहन्निति राजन्यः युद्धं वैराजन्यस्य युद्धेनैवैनगोस समर्थयति अक्लुप्ता वा एतस्यर्तव इत्याहुः योऽश्वमेधेन यजत इति तिस्रोऽन्यो गायति तिस्रोऽन्यः षट् सम्पद्यन्ते षट्वार्तवः ऋतूनेवास्मै कल्पयतः ताभ्यागो सग्धस्थायाम् अनोयुक्ते च शते च ददाति शतायुः पुरुषस्यतेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति हरिः ओम्
గోవింద హరి గోవింద గోవింద హరి గోవింద.